आकाशवाण्याः दिल्ली केन्द्रं संस्कृत सौरभम् इति कार्यक्रमस्यान्तर्गतं साम्प्रतं वार्ता प्रसार्यते, यस्याः विषयो वर्तते भारतीय ज्ञान प्रणाली संस्कृतं च। वार्ताकारो वर्तते डॉक्टर पंकज कुमार मिश्रः। भारतं संस्कृतिः संस्कृतं चेति त्रयः एव शब्दाः न केवलं शब्दाः एव सन्ति, प्रत्येकं भारतीयस्य भावाः अपि सन्ति। एतेषु भारतीय संस्कृतेः संरक्षणार्थं संवर्धनार्थं वा भारतीय ज्ञान प्रणाल्याः ज्ञानं परमावश्यकमस्ति। अतएव राष्ट्रीय शिक्षा नीतौ अपि, या खलु NEP 2020 इति नाम्ना प्रथितं वर्तते, बहुभाषावादस्य प्रासंगिकत्वं संस्थापयन् शिक्षाक्षेत्रस्य प्रायः सर्वेषु स्तरेषु संस्कृतं समुन्नेतुं प्रयतते। प्राचीन भारतीय ज्ञान प्रणाल्याः महत्तमं वैशिष्ट्यम् इदमासीत् यत् गुरवः प्रतिछात्रं सविशेषं ध्यानमादधाति स्म। संवादमाध्यमेन प्रश्नोत्तरमाध्यमेन च गुरवः शिष्याणां सामर्थ्यस्य अर्हतायाश्च विषये परिचयं प्राप्नोति स्म। अतः औपचारिक मूल्याङ्कनस्य आवश्यकता नैवावशिष्यते स्म। अत्र प्रश्नोऽयमुत्पद्यते यत् किं नाम संस्कृतं, किं वा तस्य स्वरूपम्, उत वा किं वा संस्कृतभाषायाः योगदानम्। तत्रोच्यते संस्कृतं संस्करणं मनसः आत्मनो वेति। संस्कृतभाषेयं मानव मनसः अज्ञानम् अपनयति, चित्तभ्रमम् अपहरति, संहरति च अविद्यातमः, प्रकाशयति च ज्ञानज्योतिः, संस्थापयति च सत्यवृत्तिं, दारयति च दुर्गुणततिं, प्रसादयति च निर्मलं चेतः, समादधाति च शान्तिम्। भाषेयं खलु मानवस्य, राष्ट्रस्य, अखिल विश्वस्य अपि उपकर्त्री। संस्कृतमन्तरा न कोऽपि मानवः, समाजो वा शान्तिमधिगन्तुं समर्थः। संस्कृतमेव मानवस्य क्षेमकरं, जीवन संचालकं, स्वान्तः सुखदायकं च वर्तते। संस्कृतभाषा एव मानव हृदयेषु विश्वबन्धुत्व सद्भावनामुत्पाद्य अखिल लोकहिताय कल्पते। भारतीय भाषा संस्कृतं खलु निखिलातिशायि गरिष्ठ गुण गरिम्ना समस्त विश्व संस्कृति वियन मंडले सावित्रं ज्योतिरिव देदीप्यते। निखिलमपि संस्कृत वाङ्मयं, विशेषतः औपनिषद साहित्यं व्याप्तम् आध्यात्मिकी भावनया। अध्यात्म विद्या प्रधानासु उपनिषत्सु संवाद रूपेण अति मनोहराः उपदेशाः समुल्लसन्ति। सर्वेषां संवादानां तात्पर्य विषय भूतोऽर्थः आत्मनमधिकृत्यैव प्रस्तुतः। छान्दोग्योपनिषद, बृहदारण्यकोपनिषद चेति उपनिषद्द्वयम् अतीव महत्वपूर्णं, बृहदाकारकं च। तत्र छान्दोग्योपनिषदि तृतीये भागे घोराङ्गिरस नाम्नो महर्षेः श्रीकृष्णेन ब्रह्मविद्योपार्जितेति वर्णितम्। षष्ठे च भागे उद्दालकारुणेयात् तदात्मजेन श्वेतकेतु आरुणेयेन ब्रह्मविद्या प्राप्ति विवेचनम्। एवं उपनिषन्नाम अध्यात्म विद्या परमतीवोज्ज्वलं मनसः आत्मनश्च अतीव शान्तिप्रदं ब्रह्मविद्या तन्त्रम्। अनेनैव कारणेन महाकविना दण्डिना स्वीये काव्यादर्शे समुद्घोषितं वर्तते यत् संस्कृतं नाम दैवी वागन्वाख्याता महर्षिभिः। अस्माकं भारतीय ज्ञान प्रणाल्या सविशेषं मानवानां सर्वांगीण विकासः उररीकृतः। विनम्रता, सत्यानुशासन, आत्मनिर्भरता, सम्मान प्रभृतीनि मूल्यानि अङ्गीकृतानि। इदमेव कारणमस्ति यत् भारते शिक्षायाः स्वरूपं, वैज्ञानिकतां च प्राप्तुम् अर्हं, जीवने च सहायकं वर्तते। चरक, सुश्रुत, आर्यभट्ट, वराहमिहिर, कौटिल्य, कणादादीनां प्राचीन भारतस्य विदुषां विचारान्, कार्याणि च वर्तमान पाठ्यक्रमे विद्यालयतः प्राक् विश्वविद्यालयपर्यन्तं समावेशयितुं प्रस्तावो वर्तते। भारतीय ज्ञान प्रणाल्याः दृष्ट्या अवलोकयेत् चेत् अशेषं हि वैदिक वाङ्मयं, रामायणं, महाभारतं, पुराणं, स्मृतिग्रन्थाः, दर्शनं, धर्मग्रन्थाः, काव्यानि, नाटकानि, व्याकरणं, ज्योतिषशास्त्राणि संस्कृतभाषायामेव वर्तन्ते।
भारतस्य पारम्परिकस्य च ज्ञानस्य महिमानम् अभिवर्धयन्ति, यत् भारतीय सभ्यतां संस्कृतिं च रक्षितुं पूर्णतः सहायकं वर्तते। संस्कृतेनैव संस्कृतस्य परिष्कृतस्य समाजस्य निर्माणं भवति। संस्कारैः कायिकेन, वाचिकेन, मानसिकेन च पवित्रत्वेन साकं पर्यावरणमपि स्वच्छं भवति। अनेन अस्माकं शिक्षा व्यवस्थायाम् अस्माकं भारतीय मूल्यस्य ज्ञानस्य च सुस्पष्टं निदर्शनं परिलक्ष्यते। अस्मिन्नेव उपक्रमे कला संस्कृति मध्ये सामञ्जस्य स्थापनाय अपि अनारतं प्रयासः क्रियते। महत्वपूर्णमिदं वर्तते यत् अस्माकं न्यासरूपा भारतीय ज्ञान प्रणाली पुनः अवाप्यते। अस्माकं न्यासरूपा भारतीय ज्ञान प्रणाली पुनः अवाप्येत्। जगति च कार्यप्रवर्तनाय भारतीय प्रणाली प्रदर्शयेत्। अस्यां प्रणाल्यां गणित, खगोल विज्ञान, दर्शन, योग, वास्तुकला, चिकित्सा, कृषि, अभियांत्रिकी, भाषा विज्ञान, साहित्यादीनि समाविष्टानि सन्ति। संस्कृतमिदं सर्वभाव समन्वितं वर्तते। लोककल्याणाय, मानव विकासाय च ज्ञानं मार्गं प्रकाशयति। संस्कृतं केवलं भाषा मात्रमेव नैव वर्तते, प्रत्युत स्वीये नीतिं, लोकनीतिं, राजनीतिमपि आदधाति। महाकवि कालिदासो भवतु, कौटिल्यो वा, सर्वे एकस्वरेण लोककल्याणं समुद्घोषयति। तद्यथा प्रवर्ततां प्रकृतिहिताय पार्थिवः, राजा प्रकृतिरञ्जनात्, प्रजानां च हिते हितम्। भारतीय ज्ञान प्रणाली इयं गत्यात्मिकया व्यापक दृष्ट्या च भारतस्य जीवनोपयोगि वाञ्छां काङ्क्षां च प्रस्तुवन्ती, सर्वजन हिताय, सर्वजन सुखाय च अस्माकं राष्ट्रस्य गौरवशालिनम् अतीतं परम्परां च सुस्थापयिष्यति। संस्कृत भाषेयं वर्गभेदो नैव करोति। अतः खलु अत्र यत्र विश्वं भवत्येकनीडम् इत्यस्य समुद्घोषणापि प्राप्यते। कथितं च पंचतन्त्रे हितोपदेशेऽपि अयं निजः परो वेति, गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। वसुधैव कुटुम्बकं मन्ये विश्वकल्याणाय एकं मूल मन्त्र अत्र समुपस्थितमस्ति। G20 इत्यस्मिन् अन्ताराष्ट्रीय सम्मेलनेऽपि मन्ये वसुधैव कुटुम्बकम् एव तत्र मूल मन्त्रमासीत्। वैदिकी लौकिकी च रूपद्वयं वर्तते संस्कृतस्य, परं वैचारिक दृष्ट्या उभयोरपि न किमपि वैषम्यम्। द्वे अपि भारतीय ज्ञान प्रणालीमेव विस्तारयतः। एकतः वेदेषु अक्षरमादिव्यः कृषिमित् कृषस्व सन्देशः प्राप्यते, अपरतश्च ज्ञानस्य किं स्वरूपं वर्तते तद् भाषते श्रीमद्भगवद्गीता। तद्यथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। उपनिषत् कथयति सा विद्याया विमुक्तये, विद्यया मृतमश्नुते इति। भाषेयं संस्कृतिवाहिका, ज्ञानप्रेरिका, सत्कर्म प्रवर्तिता च वर्तते। वैज्ञानिकी भाषेयं स्वसंरचना कारणात् सर्वासु भाषासु अन्यतमा विशिष्टा च। अतः खलु कथ्यते सरस सुबोधा विश्वमनोज्ञा, ललिता हृद्या रमणीया, अमृतवाणी संस्कृत भाषा, नैव क्लिष्टा न च कठिना। संस्कृतं विना भारतीय ज्ञान परंपरायाः, भारतीय ज्ञान प्रणाल्याश्च कल्पनैव दुष्करा। आवेदात् आधुनिक लेखन पर्यन्तं परम्परेयं सर्वैरनुकरणीया। भाषेयम् अद्य संस्कृतस्य आवश्यकतामनुभूय प्रायशः शिक्षणस्य सर्वाः विधाः संस्कृत ज्ञानं स्वीकुर्वन्ति, स्वीये स्वीये पाठ्यक्रमे च समादधति। किं बहुना संस्कृतमेव भारतं, भारतमेव संस्कृतं, ज्ञानमेव संस्कृतं, संस्कृतमेव ज्ञानमिति। साम्प्रतं भवन्तः भवत्यश्च शृण्वन्ति स्म एकां वार्तां, यस्याः विषय आसीत् भारतीय ज्ञान प्रणाली संस्कृतं च। वार्ताकारः आसीत् डॉक्टर पंकज कुमार मिश्रः। अनेनैव साकं कार्यक्रमोऽयं सम्पन्नतां याति। नमस्करोमि।